గోవింద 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 कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रियवतु श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् सुवर्णः पार्जन्यः सुपर्ण इति सुपर्णः पार्जन्यो हंसः हंसो वृकः वृको वृषदंशः वृषदंशस्ते त ऐन्द्राः ऐन्द्रा अपाम् अपामुद्रः उद्रोर्यम्णे अर्यम्णे लोपाशः लोपाशः सिंहः सिंहो नकुलः नकुलो व्याघ्रः व्याघ्रस्ते ते महेन्द्राय महेन्द्राय कामाय महेन्द्रायेति महा इन्द्राय कामाय परस्वान् परस्वानिति परस्वान् आग्नेयः कृष्णग्रीवः कृष्णग्रीवः सारस्वती कृष्णग्रीव इति कृष्णग्रीवः सारस्वती मेषी मेषी बभ्रुः बभ्रुः सौम्यः सौम्यः पौष्णः पौष्णः श्यामः श्यामः शितिपृष्ठः शितिपृष्ठो बृहस्पत्यः शितिपृष्ठ इति शितिपृष्ठः बृहस्पत्यः शिल्पः शिल्पो वैश्वदेवः वैश्वदेव ऐन्द्रः वैश्वदेव इति वैश्वदेवः ऐन्द्रोरुणः अरुणो मारुतः मारुतः कल्माषः कल्माष ऐन्द्राग्नः ऐन्द्राग्नः सगोहितः ऐन्द्राग्न इत्यैन्द्र अग्नः सगोहितो धोरामः सगोहित इति संहितः अधोरामः सावित्रः अधोराम इत्यधः रामः सावित्रो वारुणः वारुणः पेत्वः पेत्व इति पेत्वः अश्वस्तूपरः तूपरो गोमृगः गोमृगस्ते गोमृग इति गोमृगः ते प्राजापत्याः प्राजापत्या आग्नेयौ प्राजापत्या इति प्राजापत्याः आग्नेयौ कृष्णग्रीवौ कृष्णग्रीवौ त्वाष्ट्रौ कृष्णग्रीवाविति कृष्णग्रीवौ त्वाष्ट्रौ लोमशसक्थौ लोमशसक्थौ शितिपृष्ठौ लोमशसक्थाविति लोमशसक्थौ शितिपृष्ठौ बृहस्पत्यौ शितिपृष्ठाविति शितिपृष्ठौ बृहस्पत्यौ धात्रे धात्रे पृषोदरः पृषोदरः सौर्यः पृषोदर इति पृषा उदरः सौर्यो बलक्षः बलक्षः पेत्वः पेत्व इति पेत्वः अग्नये नीकवते
अनीकवते रोहिताञ्जिः अनीकवत इत्यनीकावते रोहिताञ्जिरनड्वान् रोहिताञ्जिरिति रोहिता अञ्जिः अनड्वानधो रामौ अधो रामौ सावित्रौ अधो रामावित्यधः रामौ सावित्रौ पौष्णौ पौष्णौ रजतनाभी रजतनाभी वैश्वदेवौ रजतनाभी रजतनाभी वैश्वदेवौ पिशङ्गौ वैश्वदेवाविति वैश्वदेवौ पिशङ्गौ तु परौ मारुतः मारुतः कल्माषः कल्माष आग्नेयः आग्नेयः कृष्णः कृष्णोऽजः अजः सारस्वती सारस्वती मेषी मेषी वारुणः वारुणः कृष्णः कृष्ण एकशितिपात् एकशितिपात् पेत्वः एकशितिपादित्येकाशितिपात् पेत्व इति पेत्वः हिरण्यवर्णाः शुचयः हिरण्यवर्णा इति हिरण्यवर्णाः शुचयः पावकाः पावकायासु यासु जातः जातः कश्यपः कश्यपो यासु यास्विन्द्रः इन्द्र इतीन्द्रः अग्नियाः या गर्भम् गर्भम् दधिरे दधिरे विरूपाः विरूपास्ताः विरूपा इति विरूपाः तानः न आपः आपश्यम् शग्दस्योनाः स्योना भवन्तु भवन्त्विति भवन्तु या साधु राजा राजा वरुणः वरुणो याति याति मध्ये मध्ये सत्यानृते सत्यानृते अवपश्यन् सत्यानृते इति सत्यानृते अवपश्यन् जनानाम् अवपश्यन्नित्यवापश्यन् जनानामिति जनानाम् मधुश्च्युतः शुचयः मधुश्च्युत इति मधुश्च्युतः शुचयो याः याः पावकाः पावकास्ताः तानः न आपः आपश्यन् शग्दस्योनाः स्योना भवन्तु भवन्त्विति भवन्तु यासाम् देवाः देवा दिवि दिवि कृण्वन्ति कृण्वन्ति भक्षम् भक्षं याः या अन्तरिक्षे अन्तरिक्षे बहुधा बहुधा भवन्ति बहुधेति बहुधा भवन्तीति भवन्ति याः पृथिवीम् पृथिवीम् पयसा पयसोन्दन्ति उन्दन्ति शुक्राः शुक्रास्ताः तानः न आपः आपश्यम् शग्दस्योनाः स्योना भवन्तु भवन्त्विति भवन्तु शिवेन मा चक्षुषा चक्षुषा पश्यता पश्यतापः आपः शिवया शिवया तनुवा तनुभोपा उपस्पृशत स्पृशत त्वचम् त्वचम् मे म इति मे सर्वागो अग्नीन् अग्निगोरप्सुषदः अप्सुषदो हुवे
अप्सुषद इत्यप्सु सदः हुवे वः वो मयि मयि वर्चः वर्चो बलम् बलमोजः ओजोनि निधत्ता धत्तेति धत्ता यददः अदः सम्प्रयतिः सम्प्रयतिरहौ सम्प्रयतिरिति सम्प्रयतिः अहावनदत अनदराहते हर इति हते तस्मादा आनद्यः नद्यो नाम नामस्था स्थता तावः वो नामानि नामानि सिन्धवः सिन्धव इति सिन्धवः यत्प्रेषिताः प्रेषिता वरुणेन प्रेषिता इति प्राइषिताः वरुणेन ताः ताः शीभम् शीभगो समवल्गता समवल्गतेति सम् अवल्गता तदाप्नोत् आप्नोदिन्द्रः इन्द्रो वः वो यदीः यदीस्तस्मात् तस्मादापः आपो अनु अनुस्थन स्थनेति स्थन अपकामग्स्यन्दमानाः अपकाममित्यपकामम् स्यन्दमाना अवीवरत अवीवरतवः वो हिकम् हिकमिति हिकम् इन्द्रो वः वः शक्तिभिः शक्तिभिर्देवीः शक्तिभिरिति शक्तिभिः देवीस्तस्मात् तस्माद्वाः वार्नाम नाम वः वो हितम् हितमिति हितम् एको देवः देवो अपि अप्यतिष्ठत् अधिष्ठत्स्यन्दमानाः स्यन्दमाना यथा वशमिति यथा वशम् उदानिषुः आनिशुर्मही महीरिति तस्मादुदकम् उदकमुच्यते उच्यत इत्युच्यते आपो भद्राः भद्रा घृतम् घृतमिद इदापः आप आसुः आसुरग्निशोमौ अग्निशोमौ बिभ्रति अग्निशोमावित्यग्निशोमौ बिभ्रत्यापः आप इत्ताः ता इति ताः तीव्रो रसः रसो मधुपृचामरङ्गमः मधुपृचामिति मधुपृचाम् अरङ्गम अरङ्गम इत्यरङ्गमः आमा मा प्राणेन प्राणेन सह प्राणेनेति प्राणेन सह वर्चसा वर्चसा गन्निति गन् आदित् इत्पश्यामि पश्याम्युता उत वा शृणोमि शृणोम्या आमा मा घोषः घोषो गच्छति वाङ्मनः न आसामित्यासाम् मन्ये भेजानो अमृतस्य तर्हि हिरण्यवर्णाः हिरण्यवर्णा अद्रुपम् हिरण्यवर्णा इति हिरण्यवर्णाः अद्रुपम् यदा वः व इति वः आपो हि हिष्ठ स्थामयो भुवः मयो भुवस्ताः
मयो भुव इति मयः भुवः तानः न ऊर्जे ऊर्जे दधातन दधातनेति दधातन महे रणाय रणाय चक्षसे चक्षस इति चक्षसे यो वः वः शिवतमः शिवतमो रसः शिवतम इति शिवतमः रसस्तस्य तस्य भाजयत भाजयतेह इह नः न इति नः उषतीरिव इव मातरः मातर इति मातरः तस्मा अरं गमाम गमाम वः वो यस्य यस्य क्षयाय क्षयाय जिन्वथ जिन्वथेति जिन्वथ आपो जनयथा जनयथा च नः न इति नः दिवि श्रयस्व श्रयस्वान्तरिक्षे अन्तरिक्षे यतस्व यतस्व पृथिव्या पृथिव्या सम्भव भव ब्रह्मवर्चसं ब्रह्मवर्चसमसि ब्रह्मवर्चसमिति ब्रह्मवर्चसम् असि ब्रह्मवर्चसाय ब्रह्मवर्चसाय त्वा ब्रह्मवर्चसायेति ब्रह्मवर्चसाय त्वेति त्वा अपाङ्ग्रहान् ग्रहान् गृह्णाति गृह्णात्येतत् एतद्वाव वावराजसूयम् राजसूयं यत् राजसूयमिति राजासूयम् यदेते एते ग्रहाः ग्रहाः सवः सवोऽग्निः अग्निर्वरुणसवः वरुणसवो राजसूयम् वरुणसव इति वरुणसवः राजसूयमग्निसवः राजसूयमिति राजासूयम् अग्निसवश्चित्यः अग्निसव इत्यग्निसवः चित्यस्ताभ्याम् ताभ्यामेव एव सूयते सूयतेऽथो अथो उभौ अथो इत्यथो उभावेव एव लोकौ लोकावभि अभिजयति जयति यः यश्च च राजसूयेन राजसूयेनेजानस्य राजसूयेनेति राजसूयेन ईजानस्य यः यश्च चाग्निचितः अग्निचित आपः अग्निचित इत्यग्निचितः आपो भवन्ति भवन्त्यापः आपो वै वा अग्नेः अग्नेर्भ्रातृव्याः भ्रातृव्या यत् यदपः अपोऽग्नेः अग्नेरधस्ताद् अधस्तादुपदधाति उपदधाति भ्रातृव्याभिभूत्यै उपदधातीत्युपदधाति भ्रातृव्याभिभूत्यै भवति भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै भवत्यात्मना आत्मना परा परास्य अस्य भ्रातृव्यः भ्रातृव्यो भवति भवत्यमृतम् अमृतम् वै वा आपः आपस्तस्मात् तस्मादद्भिः अद्भिरवतान्तम् अद्भिरित्यद्भिः अवतान्तमभि अवतान्तमित्यवतान्तम् अभिषिञ्चन्ति सिञ्चन्ति नार्तिम् आर्तिमा
आर्च्छति ऋच्छति सर्वम् सर्वमायुः आयुरेति एति यस्यैताः एता उपधीयन्ते उपधीयन्ते यः उपधीयन्त इत्युपधीयन्ते य उचा चैनाः एना एवं वेद वेदान्नम् अन्नं वै वा आपः आपः पशवः पशव आपः आपोन्नम् अन्नं पशवः पशवोन्नादः अन्नादः पशुमान् अन्नाद इत्यन्नादः पशुमान् भवति पशुमानिति पशुमान् भवति यस्यैताः एता उपधीयन्ते उपधीयन्ते यः उपधीयन्त इत्युपधीयन्ते य उचा चैनाः एना एवं वेद वेदद्वादश द्वादश भवन्ति द्वादश मासाः संवत्सरः संवत्सरेण संवत्सर इति संवत्सरः संवत्सरेणैव संवत्सरेणेति संवत्सरेण एवास्मै अस्मा अन्नमव अवरुन्धे रुन्धे पात्राणि भवन्ति पात्रे वै वा अन्नमद्यते सयोन्येव सयोनीति सा योनि एवान्नम् अन्नमव अवरुन्धे रुन्ध द्वादशात् पुरुषादन्नम् अन्नमत्ति यस्यैताः एता उपधीयन्ते अथो पात्रात् अथो इत्यथो पात्रान्न न छिद्यते यस्यैताः एता उपधीयन्ते यः उपधीयन्त इत्युपधीयन्ते य उचा चैनाः एना एवं वेद कुम्भाश्च च कुम्भीश्च च मिथुनानि भवन्ति मिथुनस्य प्रजात्या इति प्रजया पशुभिः प्रजयेति प्रजया पशुभिरिति पशुभिः मिथुनैर्जायते यस्यैताः एता उपधीयन्ते यः उपधीयन्त इत्युपधीयन्ते य उचा चैनाः एना एवं वेद शुग्वै वा अग्निः सह सोऽध्वर्युम् यजमानम् प्रजाशुचा प्रजा इति प्राजाः शुचार्पयति यदपः उपदधाति शुचम्
उपदधातीत्युपदधाति शुचमेव एवास्य अस्य शमयति शमयति नार्तिम् आर्तिमा आर्च्छति ऋच्छत्यध्वर्युः अध्वर्युर्न यजमानः यजमानः शाम्यन्ति शाम्यन्ति प्रजाः प्रजा यत्र प्रजा इति प्रजाः यत्रैताः एता उपधीयन्ते उपधीयन्ते पाम् उपधीयन्त इत्युपधीयन्ते अपां वै वा एतानि एतानि हृदयानि हृदयानि यद् यदेताः एता आपः आपो यद् यदेताः एता अपः अप उपदधाति उपदधाति दिव्याभिः उपदधातीत्युपदधाति दिव्याभिरेव एवैनाः एनाः सगं सृजति सृजति वर्षकः वर्षकः पर्जन्यः पर्जन्यो भवति भवति यः यो वै वा एतासामायतनम् आयतनम् क्लृप्तिम् आयतनमित्यायतनम् क्लृप्तिम् वेद वेदायतनवान् आयतनवान् भवति आयतनवानित्यायतनवान् भवति कल्पते कल्पतेऽस्मै अस्मा अनुसीतम् अनुसीतमुप अनुसीतमित्यनुसीतम् उपदधाति दधात्येतद् एतद्वै वा आसाम् आसामायतनम् आयतनमेषा आयतनमित्यायतनम् एषा क्लृप्तिः क्लृप्तिर्यः य एवम् एवम् वेद वेदायतनवान् आयतनवान् भवति आयतनवानित्यायतनवान् भवति कल्पते कल्पतेऽस्मै अस्मै द्वन्द्वम् द्वन्द्वमन्याः द्वन्द्वमिति द्वन्द्वम् अन्या उपदधाति दधाति चतस्रः चतस्रो मध्ये मध्ये धृत्यै धृत्या अन्नम् अन्नम् वै वा इष्टकाः इष्टका एतत् एतत् खलु खलु वै वै साक्षात् साक्षादन्नम् साक्षादिति साक्षात् अन्नम् यत् यदेषः एष चरुः चरुर्यत् यदेतम् एतम् चरुम् चरुमुपदधाति उपदधाति साक्षात् उपदधातीत्युपदधाति साक्षादेव साक्षादिति साक्षात् एवास्मै अस्मा अन्नम् अन्नमव अवरुन्धे रुन्धे मध्यतः मध्यत उपदधाति दधाति मध्यतः मध्यत एवास्मै अस्मा अन्नम् अन्नम् दधाति दधाति तस्मात् तस्मान्मध्यतः मध्यतोऽन्नम् अन्नमद्यते अद्यते बारहस्पत्यः बारहस्पत्यो भवति भवति ब्रह्म ब्रह्म वै वै देवानाम् देवानाम् बृहस्पतिः बृहस्पतिर्ब्रह्मणा ब्रह्मणैव एवास्मै अस्मा अन्नम्
अन्नमव अवरुन्धे रुन्धे ब्रह्मवर्चसम् ब्रह्मवर्चसमसि ब्रह्मवर्चसमिति ब्रह्म वर्चसम् असि ब्रह्मवर्चसाय ब्रह्मवर्चसाय त्वा ब्रह्मवर्चसायेति ब्रह्म वर्चसाय त्वेति इत्याह आह तेजस्वी तेजस्वी ब्रह्मवर्चसी ब्रह्मवर्चसी भवति ब्रह्मवर्चसीति ब्रह्म वर्चसी भवति यस्यैषः एष उपधीयते उपधीयते यः उपधीयत इत्युपधीयते य उच चैनम् एनमेवम् एवं वेद वेदेति वेद भूतेष्टका भुव भूतेष्टका इति भूत इष्टकाः उपदधाति दधात्यत्रात्र अत्रात्र वै अत्रात्रेत्यत्र अत्र वै मृत्युः मृत्युर्जायते जायते यत्र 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 यत्रैव यत्र यत्रेति यत्र यत्र एव मृत्युः मृत्युर्जायते जायते ततः तत एव एवैनम् एनमव अवयजते यजते तस्मात् तस्मादग्निचित् अग्निचित् सर्वम् अग्निचिदित्यग्निचित् सर्वमायुः आयुरेति एति सर्वे सर्वे हि ह्यस्य अस्य मृत्यवः मृत्यवो वेष्टाः अवेष्टास्तस्मात् अवेष्टा इत्यवशिष्टाः तस्मादग्निचित् अग्निचिन्न अग्निचिदित्यग्निचित् नाभिचरित वै अभिचरित वै प्रत्यग अभिचरित वा इत्यभिचरित वै प्रत्यगेनम् एनमभिचारः अभिचारस्तृणुते अभिचार इत्यभिचारः स्तृणुते सूयते सूयते वै वा एषः एष यः योऽग्निम् अग्निम् चिनुते चिनुते देवसुवाम् देवसुवामेतानि देवसुवामिति देवसुवाम् एतानि हवीगुंषि हवीगुंषि भवन्ति भवन्त्येतावन्तः एतावन्तो वै वै देवानाम् देवानागुंसवाः सवास्ते त एवास्मै अस्मै सवान् सवान् प्रयच्छन्ति यच्छन्ति ते त एनम् एनगो सुवन्ते सुवन्ते सवः सवोऽग्निः अग्निर्वरुणसवः वरुणसवो राजसूयम् वरुणसव इति वरुणसवः राजसूयम् ब्रह्मसवः राजसूयमिति राजसूयम् ब्रह्मसवश्चित्यः ब्रह्मसव इति ब्रह्मसवः चित्यो देवस्य देवस्य त्वा सवितुः सवितुः प्रसवे प्रसव इति प्रसवे इत्याह आह सवितुर्प्रसूतः सवितुर्प्रसूत एव सवितुर्प्रसूत इति सवितुर्प्रसूतः एवैनम् एनम् ब्रह्मणा देवताभिः देवताभिरभि अभिषिञ्चति अन्नस्याभि अन्नस्येत्यन्नस्य
अभिषिञ्चति सिञ्चत्यन्नस्यान्नस्य अन्नस्यान्नस्यावरुद्ध्यै अन्नस्यान्नस्येत्यन्नस्य अन्नस्य अवरुद्ध्यै पुरस्तात् अवरुद्ध्या इत्यवरुद्ध्यै पुरस्तात् प्रत्यञ्चमभि अभिषिञ्चति सिञ्चति पुरस्तात् पुरस्ताद्धि हि प्रतीचीनमन्नम् अन्नमद्यते अद्यते शीर्षतः शीर्षतोभि अभिषिञ्चति सिञ्चति शीर्षतः शीर्षतो हि ह्यन्नम् अन्नमद्यते अद्यत आमुखाद् मुखादन्ववस्रावयति अन्ववस्रावयति मुखतः अन्ववस्रावयतीत्यनु अवस्रावयति मुखत एवास्मै अस्मा अन्नाद्यम् दधाति अन्नाद्यमित्यन्नाद्यम् ददात्यग्नेः अग्नेस्त्वा साम्राज्येनाभि साम्राज्येनेति साम्राज्येन अभिषिञ्चामि सिञ्चामीति इत्याह आहैषः एष वै वा अग्नेः सवः सवस्तेन तेनैव एनमभि अभिषिञ्चति सिञ्चति बृहस्पतेस्त्वा साम्राज्येनाभि साम्राज्येनेति साम्राज्येन अभिषिञ्चामि सिञ्चामीति इत्याह आह ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्मणा ब्रह्मणैव एनमभि अभिषिञ्चति सिञ्चतीन्द्रस्य त्वा साम्राज्येनाभि साम्राज्येनेति साम्राज्येन अभिषिञ्चामि सिञ्चामीति इत्याह आहेन्द्रियम् अस्मिन्नुपरिष्टात् दधात्येतद्वै राजसूयस्य रूपम् राजसूयस्येति राजसूयस्य रूपं य एवम् विद्वानग्निम् चिनुत उभावेव लोकावभि अभिजयति यश्च राजसूयेने जानस्य राजसूयेनेति राजसूयेन ईजानस्य यश्च चाग्निचितः अग्निचित इन्द्रस्य अग्निचित इत्यग्निचितः इन्द्रस्य सुषुबाणस्य दशधेन्द्रियम् दशधेति दशधा इन्द्रियम् वीर्यम् परापतत् अपतत्तत् तद्देवाः सौत्रामण्यासम् समभरन् सूयते वै वा एषयः योऽग्निम् चिनुते
चिनुतेऽग्निम् अग्निम् चित्वा सौत्रामण्या यजेतेन्द्रियम् इन्द्रियमेव वीर्यगो संभृत्येति संभृत्य आत्मन् धत्त इति धत्ते सजोरब्दः सजोरिति साजोः अब्दो अयावभिः सजोः अयावभिरित्ययावाभिः सजोरुषाः सजोरिति साजोः उषा अरुणिभिः सजोः सजोः सूर्यः सजोरिति साजोः सूर्य एतशेन सजोषावश्विना सजोषामिति साजोषौ अश्विना दगूंसोभिः सजोः दगूंसोभिरिति दगूंसः सजोरग्निः सजोरिति साजोः अग्निर्वैश्वानरः वैश्वानर इडाभिर्घृतेन स्वाहा संवत्सरो वै संवत्सर इति संवत्सरः वा अब्दो मासा अयावा उषा अरुणी सूर्य एतश इमे अश्विना इमे अश्विना संवत्सरोऽग्निः संवत्सर इति संवत्सरः अग्निर्वैश्वानरः वैश्वानरः पशव इडा पशवो घृतगो संवत्सरम् पशवः संवत्सरमिति संवत्सरम् पशवोनु जायन्ते संवत्सरेणैव संवत्सरेणेति संवत्सरेण एवास्मै पशून् जनयति दर्भस्तम्भे जुहोति दर्भस्तम्भ इति दर्भस्तम्भे जुहोति यद्वै कान्ताय कल्याणनिधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम् गोविन्द हरि गोविन्द गोविन्द हरि गोविन्द ॐ नमो